श्रीमन्नारायणीयं दशकं 15 कपिलोपदेशं मतिरिह गुणसक्ता बन्धकृतेष्वसक्तात्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिम् महदनुगम लभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृति महदहंकाराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पुरुषः पञ्चविंशः इति विदित विभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजनतत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलये तानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीलाकर्णनैः कीर्तनाद्यैर्मयि सुरसरिदोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः आहः बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं
देवहूत्यैन्यगादी। पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी। मयि निहितमकामं कर्म तोदक्पथार्थं कपिलतनुरित्तित्वं देवहूत्यैन्यगादी। इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगी संघैः। विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम्। परम किमु बहूक्त्या त्वत्पदां भोजभक्तिं सकल भय विनेत्रीं सर्वकामोपनेत्रीं। वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्वभक्तिम्। ॐ श्रीकृष्णाय परब्रह्मणे नमः।